हरि ओम। नमस्कार मित्राणि, अहमश्री गणेशर महान्ता BSS के यूट्यूब पक्षतः भवतां भवतां च सर्वेषां हार्दं हार्दं स्वागतं करोमि। मित्राणि, आगच्छन्तु अद्य वयं UGC नेट् संस्कृत 25 कोड् 2012 वर्षस्य जून् मासस्य तृतीयप्रश्नपत्रस्य समाधानं कुर्मः। तर्हि आगच्छन्तु। हा, ततः पूर्वं एषा सूचना, यदि BSS यूट्यूब चैनल मध्ये नवागताः सन्ति अवश्यमेव अस्माकं चैनल सब्स्क्राइब कुर्वन्तु, वीडियो लाइक कुर्वन्तु, अस्माकम् उत्साहवर्धनार्थं मित्राणां सकाशात् अपि शेर् कुर्वन्तु। ये संस्कृत छात्राः सन्ति, मित्राणि सन्ति, तेषां प्रति प्रेषयन्तु। तर्हि पश्यन्तु, प्रथमः प्रश्नः, राजन्तम् अधराणाम् इति पठ्यते पृथ्वी सूक्ते, अग्नि सूक्ते, विष्णु सूक्ते, वाक् सूक्ते। विकल्पान् पश्यन्तु। अयं मन्त्रः अस्ति अस्माकं ऋग्वेदस्य अग्निसूक्ते एव। राजन्तम् अधराणां गपामृतस्य दिदिभिं वर्धमानं स्वेदमे, अग्निसूक्ते एव अस्ति। तर्हि अयं मन्त्रः अग्निसूक्तस्य। ऑप्शन बी समीचीनः विकल्पः। तथैव द्वितीय प्रश्न, कति लक्षणयुक्तः ग्रन्थवाचक ब्राह्मणशब्दः? कति लक्षणयुक्तः? तर्हि ऑप्शन ए 12, 15, 10, 8। मित्राणि, एतादृशः महत्वपूर्णः प्रश्नः प्राय प्रवेशिका परीक्षायाम् आगच्छन्ति। UGC नेट् परीक्षायां तु मॉडेल क्वेश्चन एव। या कापि परीक्षा कृते प्रस्तुति भवतां भवति, UGC नेट् प्रश्नपत्रमेव आदौ समाधानं कुर्वन्तु। तदा एव बहु ज्ञानं लभ्यते कीदृशाः प्रश्नाः प्रवेशिका परीक्षायाम् आगच्छन्ति। तर्हि पश्यन्तु, कति लक्षणयुक्तः ग्रन्थवाचक ब्राह्मणशब्दः? ऑप्शन ए 10, ऑप्शन ए 12, ऑप्शन बी 15, ऑप्शन सी 10, ऑप्शन डी 8। तर्हि 10 एव। CPP क्लास मध्ये अपि अस्माकम् आलोचनं जातं। हेतु, निर्वचन, निन्दा, प्रशंसा, संशय, विधि, परिक्रिया, कल्पः, व्यवधारणा, कल्पना। तथैव तृतीय प्रश्न, पर्णो मासेष्टौ कति प्रयाजाः भवन्ति? पर्णो मासेष्टौ कति प्रयाजाः भवन्ति? ऑप्शन ए 7, ऑप्शन बी 10, ऑप्शन सी 8, ऑप्शन डी 5। तर्हि समीचीनमेव। पर्णो मासेष्टौ 5 प्रयाजाः भवन्ति। प्रयाजः। तदेव प्रश्न पश्यन्तु। चतुर्थ प्रश्न, अयं प्रश्नः अस्ति, पञ्चमहायज्ञाः पञ्चमहायज्ञाः किमर्थम् अनुष्ठीयन्ते? ऑप्शन ए जलशान्तये, ऑप्शन बी वास्तुदोष विनिवृत्तये, ऑप्शन सी पञ्चशून्यदोष नाशाय, डी धनलाभाय। तर्हि समीचीनमेव ऑप्शन सी पञ्चशून्यदोष नाशाय। अग्रे सरामः। तदेव शून्यशेप आख्यान प्राधान्य स्तुतः देवः। अस्माकं ऋग्वेदस्य ऐत्तरीय आरण्यके अस्ति एव शून्यशेप आख्यानं। शून्यशेप आख्याने प्राधान्य स्तुतः देवः। ऑप्शन ए कुबेर, बी इंद्र, सी विष्णु, डी वरुणः। तर्हि वरुणदेवस्य एव स्तुतिः भवति। ऑप्शन डी समीचीनम्। तथैव प्रश्न अस्ति, षष्ठ प्रश्न, मन्त्रेषु अनुदातस्वराङ्कनं क्रियते कुत्र क्रियते? मन्त्रेषु अनुदातस्वराङ्कनम्, अनुदातस्य अङ्कनम्, अनुदातस्वरस्य अङ्कनं कुत्र भवति? ऑप्शन ए मध्ये, ऑप्शन बी उपरिष्टात्, ऑप्शन सी अधः, ऑप्शन डी वामतः। ऑप्शन सी समीचीनम्, अधः। लाइक कुर्वन्तु मित्राणि। यदि किमपि शिक्षणाय भवति चेत् अस्माकम् उत्साहवर्धनार्थं लाइक कुर्वन्तु।
सप्तम प्रश्न यज्ञ विधिम अधिकृत्य मंत्र व्याख्यानं क्रियते बहुवारं मया दृष्टं प्रश्नायं प्रायः प्रवेशिका परीक्षायाम् आगच्छति यज्ञ विधिम अधिकृत मंत्र व्याख्यानं केन कृतं तर्हि ऑप्शन ए अरविंद ऑप्शन बी विंटरनीज ऑप्शन सी दयानंद ऑप्शन डी सायण सायणाचार्य ऑप्शन डी समीचीनः आचार्य सायण यज्ञं विधिम् आधारीकृत्य मन्त्राणां व्याख्यानं कृतं तदेव प्रश्नः अस्ति अष्टम प्रश्न येषु अर्वाचीनः वेदभाष्यकारः न भवति एतेषु विकल्पेषु अर्वाचीनः कः नास्ति इति जिज्ञासा तर्हि ऑप्शन ए मैक्स मुलर अर्वाचीनः अस्ति वेबर अपि अर्वाचीनः अस्ति सी अरविन्द अपि डी आचार्य सायण सायण तु एतेषु विकल्पेषु प्राचीन वेदभाष्यकारः अस्ति न तु अर्वाचीन तदेव प्रश्नः अस्ति ईशावास्योपनिषत् ईशावास्योपनिषत् केन वेदेन सह सम्बन्धः ऑप्शन ए ऋग्वेदेन ऑप्शन बी कृष्ण यजुर्वेदेन ऑप्शन सी शुक्ल यजुर्वेदेन ऑप्शन डी सामवेदेन तर्हि शुक्ल यजुर्वेदेन सह सम्बन्धः अस्तु दशम प्रश्नः अस्ति कवि मनीषी परिभू स्वयंभू कुत्रेय मुक्तिः कवि मनीषी परिभू स्वयंभू कुत्रेय मुक्ति ऑप्शन ए भगवत गीतायाम ऑप्शन बी ईशावास्योपनिषदि ऑप्शन सी कठोपनिषदि ऑप्शन डी श्रीमद् भागवते तर्हि ईशावास्योपनिषदि एव वर्तते मंत्र क्रमांक अष्टम तथैव पश्यन्तु कठोपनिषदि एव रथस्वरूपमस्ति ततः एव प्रश्न एतेषु सारथी को उच्यते विकल्पेषु सारथी कः इति जिज्ञासा तर्हि आत्मा वि शरीरम सी मन डी बुद्धि तर्हि तत्र रथरूपके रथरूपकं यत् वर्णना अस्ति कठोपनिषदि आत्मनं रथिनं विधि शरीरं रथमेवतु तत्र मनः प्रगृह्यं बुद्धि सारथी इति उच्यते बुद्धि सारथी तर्हि एतेषु सारथी कः ऑप्शन डी बुद्धि एव सारथी तदेव प्रश्न द्वादश अश्वस्य मेध्यस्य लमानि कानि उच्यन्ते अश्वस्य मेध्यस्य लमानि कानि उच्यन्ते ऑप्शन बी ऋतवः ऑप्शन बी दिशा ऑप्शन सी नक्षत्राणि ऑप्शन डी औषधयश्च वनस्पतयश्च तर्हि समीचीनमेव अश्वस्य मेध्यस्य लमानि उच्यन्ते ऑप्शन डी औषधयश्च वनस्पतयश्च तथैव इम्पोर्टेंट प्रश्नः अस्ति विद्यया विनन्दे अमृतम् इति कुत्र उपदिष्टम् विद्यया विनन्दे अमृतम् इति कुत्र उपदिष्टम् ऑप्शन ए ईशावास्योपनिषदि ऑप्शन बी केनोपनिषदि ऑप्शन सी तैत्तिरीयोपनिषदि ऑप्शन डी कठोपनिषदि तर्हि विद्यया विनन्दे अमृतम् केनोपनिषदि वर्तते सामवेदस्य केनोपनिषत् प्रसिद्ध अयं प्रश्न उत्तिष्ठ जाग्रत प्राप्य वरान् निबोधत उत्तिष्ठ जाग्रत्य प्राप्य वरान् निबोधत इति कुत्र उपदिश्यते ऑप्शन ए भगवत गीतायाम ऑप्शन बी श्रीमद् भागवते ऑप्शन सी कठोपनिषदि ऑप्शन डी बृहदारण्यकोपनिषदि तर्हि समीचीनमेव कठोपनिषदि वर्तते ऑप्शन सी समीचीनः पंचदश प्रश्न अस्ति जुबा स्यात् साधु जुबा जुबा स्यात् साधु जुबा कुत्र उपदिश्यते
ऑप्शन ए तैत्तिरीय उपनिषदि, ऑप्शन बी बृहदारण्यक उपनिषदि, ऑप्शन सी कठोपनिषदि, ऑप्शन डी केनोपनिषदि। तर्हि समीचीनमेव कृष्णयजुर्वेदस्य तैत्तिरीय उपनिषद। तथैव प्रश्नः अस्ति, पश्यन्तु षोडश प्रश्नः अस्ति। ऋक् प्रातिशाख्यतः प्रश्न एव सन्ध्याक्षराणि कति इति प्रश्नः अस्ति। ऑप्शन ए त्रीणि, ऑप्शन बी चत्वारि, ऑप्शन सी अष्टौ, ऑप्शन डी द्वादश। द्वादश। तर्हि समीचीनं सन्ध्याक्षराणि भवन्ति चत्वारि। नाम ए ओ ऐ औ चत्वारि एव। ए ओ ऐ औ। तथैव समानाक्षराणि यदि वयं कथयामः तर्हि समानाक्षराणि भवन्ति अष्टौ एव। अ आ हर्षै दीर्घै हर्षौ दीर्घौ ऋ ऋ। सन्ध्याक्षराणि कति इति ऋक् प्रतिशाख्ये वर्णितं, नाम चत्वारि। अस्तु, प्रश्नः आगच्छति सन्ध्याक्षराणि विषये, न चेत् तत्र समानाक्षराणि विषये प्रश्नः आगच्छति। अतः मनसि स्थापयन्तु। तदेव सप्तदश प्रश्नः अस्ति। ह्रस्वस्वर भक्ते उच्चारणकालः भवति। ह्रस्वस्वर भक्ते उच्चारणकालः भवति कियत् कालम्? ऑप्शन ए त्रिमात्राकालः, ऑप्शन बी द्विमात्राकालः, एकमात्राकालः, अर्धमात्राकालः। तर्हि ह्रस्वस्वर भक्तेः उच्चारणः निमित्तं कियत् कालम् अपेक्ष्यते? तर्हि एकमात्राकालः। तदेव राष्ट्राभिवर्धन सूक्तं कस्य शाखायां विद्यते? राष्ट्राभिवर्धनं सूक्तम् ऑप्शन ए साकल्य शाखायाम्, ऑप्शन बी कान शाखायाम्, ऑप्शन सी जमनीय शाखायां, ऑप्शन डी सौनक शाखायां। तर्हि समीचीनमेव राष्ट्राभिवर्धनं कस्य शाखायां? सौनक शाखायाम्, अथर्ववेदस्य। अग्रे गच्छामः। लाइक कुर्वन्तु मित्राणि। अस्तु, यदि त्रुटयः भवन्ति अपि कमेंट कुर्वन्तु, लिखन्तु महोदय अत्र दशः अस्ति। अस्तु, अग्निष्टम यागः वर्तते। अग्निष्टम यागः कीदृश यागः अस्ति? ऑप्शन ए पाकयज्ञः, ऑप्शन बी हवियज्ञः, ऑप्शन सी समयज्ञः, ऑप्शन डी स्मार्तयज्ञः। तर्हि अग्निष्टमः भवति समयज्ञः। समयज्ञः। अस्तु, तथैव प्रश्नः पश्यन्तु। गायत्री छन्दसि कियन्तः वर्णाः भवन्ति? गायत्री छन्दसि सीपीडी क्लास मध्ये आलोचना सर्वं जातमेव। तर्हि एषा अपि सूचना अस्ति, ये जॉइन कर्तुम् इच्छन्ति सीपीटी क्लास अस्माकं प्रचलति इदानीम्। ओडिशा पीजी एंट्रन्स् टेस्ट कृते वैदिक लिटरेचर इत्यस्य परिसमाप्तिः जातम्। इदानीं मेघदूतं पाठनं भवति। तर्हि यदि इच्छन्ति चेत् जॉइन कर्तुम् अपि शक्नुवन्ति। गायत्री छन्दसि कियन्ति वर्णाः? ऑप्शन ए 20, ऑप्शन बी 24, ऑप्शन सी 28, ऑप्शन डी 32। तर्हि वर्णाः चतुर्विंशति। ट्रिक मया उक्तमेव क्लास मध्ये। पश्यन्तु, निरुक्तानुसारं पञ्चम भावविकारः कः अस्ति? निरुक्तानुसारं पञ्चम भावविकारः। तर्हि निरुक्त यास्कविरचित निरुक्तानुसारं तत्र षड् भावविकाराः सन्ति। क्रमानुगुणं मनसि स्थापनीयमेव। जायते, अस्ति, विपरिणीमते, वर्ध्यते, अपेक्ष्यते, विनश्यते, अपक्षीयते। तर्हि पंचम भवति ऑप्शन बी
अपख्यते। कदा कदा प्रश्न आगच्छति नाम कति भावविकाराः एवं, तर्हि षट् भावविकाराः। समुद्रवन्तम् अस्मात् आपः इत्यनेन कः निर्दिशयते? समुद्रव्यन्त अस्मात् आपः इत्यनेन कः निर्दिश्यते? ऑप्शन ए मेघ, ऑप्शन बी हृदः, ऑप्शन सी समुद्र, ऑप्शन डी नदी। तर्हि समुद्र एव, ऑप्शन सी समीचीनम्। तथैव प्रश्नः अस्ति 23 प्रश्न 23 निरुक्तः एव चित् इति निपातः वर्तते। चित् इति निपातः वर्तते। ऑप्शन ए निषेधार्थे, ऑप्शन बी उपमार्थे, ऑप्शन सी शब्दार्थे, ऑप्शन डी प्रयोगार्थे। तर्हि चित् इत्यस्यत्र प्रयोगः भवति उपमार्थे। प्रायः आगच्छति प्रश्नः, एतादृशः प्रश्नः समागतः भवन्ति यूजीसी नेट मध्ये। तदेव पश्यन्तु, माङ्गलिक आचार्य महतो शास्त्रोधस्य मङ्गलार्थम् आदितः किं प्रयुक्ते? माङ्गलिकः आचार्यो महतः शास्त्रोध्यस्य मङ्गलार्थम् आदितः किं प्रयुक्ते? ऑप्शन ए काव्यम, ऑप्शन बी नित्यशब्दम, ऑप्शन सी नित्यशब्दम, ऑप्शन डी सिद्धशब्दम। तर्हि समीचीनमेव सिद्धशब्दम, ऑप्शन डी समीचीनम्। तदेव प्रश्नः अस्ति, पश्यन्तु 25 अष्टाध्यायीतः प्रश्नः अस्ति, इच् आदेश्च गुरुमतः अनुरुच इति सूत्रेण किं विधीयते? इचादेशश्च गुरुमतः अनुरुच इति सूत्रेण किं विधीयते? आम्, बी ईट्, सी वृद्धि, डी गुण। तर्हि ऑप्शन ए आम् एव। पश्यन्तु, अन्य एक प्रश्नः अस्ति अत्र, अध अंकितानां युग्मानां समीचीनं तालिका चिनुत। तर्हि अहमत्र अत्रैव रेखाङ्कनं करोमि। तर्हि प्रथमं भविष्यति प्राञ्जस्पः ए तद्धित लिंग निमित्तं लुङ् भवति क्रियातिपत्यो। तथैव प्रेस्य ब्रूहि विषः, प्रेस्य ब्रूहि विषः देवता संप्रदाने। तुल्यार्थे अतुल्यम् उपमाभ्याम तृतीयांत, तृतीया अन्यतर स्याम एवं भवति। अस्तु, तथैव 27 प्रश्न, आख्यात उपजगे इति सूत्रस्य उदाहरणं किम् इति जिज्ञासा। आख्यात उपजगे मातृनिलयते कोष्ण, वि नटस्य गाथां शृणोति, सी उपाध्यायात् अधीते, डी हिमवत गंगा प्रभवति। तर्हि आख्यात उपजगे नियमपूर्वक पठनम्। ऑप्शन सी उपाध्यायात् अधीते। 28 प्रश्न, केशक इत्यत्र कन् प्रत्ययः केन सूत्रेण विधीयते? केशक इत्यत्र कन् प्रत्ययः केन सूत्रेण विधीयते? विमुक्तादिभ्य अण्, बी स्वाङ्गेभ्यः प्रसीते, डी गुण्मासादञ्च,
डी पूर्वादीनि केशक इत्यत्र कन् प्रत्ययः भवति ऑप्शन बी स्वाङ्गेभ्यः प्रसीते तथैव पाणिनीय शिक्षानुसारं लिखितपाठः कः भवति अस्माकम् आलोचना जातमेव सीपीटी क्लास मध्ये तर्हि पाणिनीय शिक्षानुसारं लिखितपाठः ऑप्शन ए उत्तमः ऑप्शन बी उत्तमोत्तमः ऑप्शन सी अधमः ऑप्शन डी श्रेष्ठः तर्हि अधमः पाठः अधमः पाठः इति उच्यते लिखितपाठः तथैव प्रश्नमस्ति पारिवारिकी वर्गीकरणस्य कति प्रमुखभेदाः पारिवारिकी वर्गीकरणस्य कति प्रमुखभेदाः ऑप्शन ए 14 भाषाविज्ञानतः 14 ऑप्शन बी 16 ऑप्शन सी 18 ऑप्शन डी 20 तर्हि 18 तथैव प्रश्न अस्ति सांख्यदर्शने सूक्ष्म शरीरं कति तत्त्वात्मकम् सांख्यदर्शने सूक्ष्म शरीरं कति तत्त्वात्मकम् इति जिज्ञासा अस्ति ऑप्शन ए 11 ऑप्शन बी 12 ऑप्शन सी 18 ऑप्शन डी 25 तर्हि सांख्यदर्शने सूक्ष्म शरीरं 18 तत्त्वात्मकम् ऑप्शन सी तदेव पुरुषस्य निवर्तकं वाक्यम् उच्यते पुरुषस्य निवर्तकं वाक्यम् उच्यते ऑप्शन ए विधि ऑप्शन बी ए मंत्र ऑप्शन सी निषेध ऑप्शन डी अर्थवाद तर्हि पुरुषस्य निवर्तकं वाक्यं समीचीनः विकल्पः अस्ति निषेध इति उच्यते ऑप्शन सी तदेव अर्थसंग्रहस्य कः प्रणेता इति जिज्ञासा ऑप्शन ए लोकाकी भास्करः ऑप्शन बी कुमारिलभट्ट ऑप्शन डी शंभुभट्ट ऑप्शन डी अपालदेवः तर्हि लोकाकी भास्करः अर्थसंग्रहस्य प्रणेता अस्ति तदेव फठि प्रश्नः अस्ति विनियोगविधेः सहकारी भूतानि प्रमाणानि कति सन्ति विनियोगविधेः सहकारी भूतानि प्रमाणानि कति सन्ति इति जिज्ञासा अस्माकम् अर्थसंग्रहतः एव प्रश्न ऑप्शन ए 5 ऑप्शन बी 7 ऑप्शन सी 10 ऑप्शन डी 11 तर्हि 60 एव विनियोगविधे सहकारी भूतानि प्रमाणानि 60 भवन्ति यथा श्रुतिलिंग वाक्य प्रकरणं स्थान समाख्या इपडर प्रश्न अस्ति सुलभा पुरुषा राजन् सततं प्रियवादिनः अप्रियस्य तु पत्यस्य भक्ता श्रताश्च दुर्लभः श्लोकम् अमुं रावणासुरं प्रति को उक्तवान् किसने बोला उपदेश दिया रावण को ये उक्ति किसका है रामायण में ऑप्शन ए कुंभकर्ण का ऑप्शन बी सुग्रीव ऑप्शन सी विभीषण ऑप्शन डी मारीचस्य सुलभा पुरुष राजन् सततं प्रियवादिनो अप्रियस्य तु पथ्यस्य भक्ता श्रताश्च दुर्लभः प्राय प्रवेशिका परीक्षाम् आगच्छति 22 लके अति प्रसिद्धः श्रीमद्भागवत गीता महाभारतस्य कस्मिन् पर्वणि उपनिषदा लके अति प्रसिद्धः श्रीमद्भागवत गीता महाभारतस्य कस्मिन् पर्वणि अस्ति एव ऑप्शन ए अरण्य पर्वणि ऑप्शन बी भीष्म पर्वणि ऑप्शन सी शांति पर्वणि ऑप्शन डी विराट पर्वणि भीष्म पर्वणि
43 रावणसुरात् सीतायाः विमुक्तः अनया स्वप्ने दृष्टा का दृष्टा रावणसुर एव सीतायाः विमुक्तिं कृतवान् इति केन स्वप्नेन वा कया स्वप्नेन दृष्टा ऑप्शन ए मंदोदरिया ऑप्शन बी तारया ऑप्शन बी त्रिजटया कैकेय्या 3 ऑप्शन सी त्रिजट्या शीघ्रमेव समापयामः लाफ्टर् चार्ज नास्ति अस्तु तर्हि 44 प्रश्नं पश्यन्तु कीचकस्य वधं महाभारतस्य कस्मिन् पर्वणि वर्णितं कीचकवधः महाभारतस्य कस्मिन् पर्वणि अस्ति एव ऑप्शन ए उद्योगपर्वणि ऑप्शन बी विराटपर्वणि ऑप्शन सी शल्यपर्वणि द्रोणपर्वणि तर्हि समीचीनमेव विराटपर्वणि कीचकस्य वधः भवति अग्रे गच्छामः कस्मिन् पुराणे काव्यशास्त्र सम्बन्धीन विषयाः सर्वे उटङ्किताः वर्तन्ते कस्मिन् पुराणे काव्यशास्त्र सम्बन्धीन विषयाः सर्वे उटङ्किताः नाम काव्यशास्त्र चर्चा कुत्र अस्ति ऑप्शन ए ब्रह्मपुराणे ऑप्शन बी ब्रह्माण्डपुराणे ऑप्शन सी नारदपुराणे ऑप्शन डी अग्निपुराणे समीचीनम् अग्निपुराणे काव्यशास्त्र सम्बन्धिनः विचाराः सन्ति तथैव विपणन् प्रश्न पुराणेषु मौर्यवंशानां चरिता कस्मिन् पुराणे वर्णितं मौर्यवंशानां चरितं कुत्र अस्ति इति कस्मिन् पुराणे वर्णना अस्ति ऑप्शन ए वायुपुराण ऑप्शन बी वराहपुराण ऑप्शन सी वामनपुराण ऑप्शन ए विष्णुपुराण विष्णुपुराणे एव मौर्यवंशानां चरितं वर्णना प्राप्यते तदेव 47 प्रश्न ऋष्यशृङ्गः मुनेः चरितं रामायणस्य कस्मिन् काण्डे वर्णितं ऋष्यशृङ्गमुनेः चरितं रामायणस्य कस्मिन् काण्डे वर्तते ऑप्शन ए अयोध्याकाण्डे ऑप्शन बी अरण्यकाण्डे ऑप्शन सुन्दरकाण्डे ऑप्शन डी बालकाण्डे अयोध्याकाण्डे एव ऋष्यशृङ्गस्य चरितं ऋष्यशृङ्ग आख्यानं वर्णना अस्ति रामायणस्य तदेव प्रश्नः अस्ति पश्यन्तु अयं प्रश्नः आगच्छति एव अर्थशास्त्रस्य द्वितीय अधिकरणं किं वर्तते द्वितीय अधिकरणम् इति अस्ति अर्थशास्त्रस्य द्वितीय अधिकरणं किम् अस्ति ऑप्शन ए विनयाधिकरण ऑप्शन बी धर्मस्थ्यम ऑप्शन सी अधक्य प्रचार ऑप्शन डी कौण्टकशोधनम् तर्हि समीचीनमेव आदौ तु विनयाधिकरणम् अनन्तरम् अधक्यप्रचारम् धर्मस्थ्यम् 3 फॉर कौण्टकशोधनम् तर्हि द्वितीयः इति जिज्ञासा अस्ति अतः अधक्यप्रचारः समीचीनम् अर्थशास्त्रस्य द्वितीय अधिकरणं वर्तते अधक्यप्रचारः तथैव प्रश्नः अस्ति कौटिल्य अर्थशास्त्रतः एव आमत्योत्पत्तिः कुत्र उपदिष्टा आमत्योत्पत्तिः कुत्र उपदिष्टा ऑप्शन ए कौण्टकशोधने ऑप्शन बी धर्मस्थ्ये ऑप्शन सी षाड्गुण्ये ऑप्शन डी विनयाधिकारिके आमत्योत्पत्ति विषये वर्णना अस्ति कौटिल्य अर्थशास्त्रे समापयामः इतोपि प्रश्नाः सन्ति शीघ्रमेव लाइक कुर्वन्तु मित्राणि 50 प्रश्न कृतः युगस्य कालविधि उक्तः ऑप्शन ए
1000, ऑप्शन बी 2000, सी 3000, डी 4000। कृतक युगस्य समय चतुर्सहस्र वर्षात्मकः। तदेव प्रश्नः अस्ति धर्मशास्त्रतः। धर्मशास्त्र नाम मनुस्मृति ग्रंथानुसारम् अयं प्रश्नः। द्वितीय अध्याये संस्कार विषय अस्ति एव। तर्हि निष्क्रमणं संस्कार बहिनिष्करणं कर्तव्यं कदा कर्तव्यम्? ऑप्शन ए प्रथम मासे, बी द्वितीय मासे, सी तृतीय मासे, चतुर्थ मासे। तर्हि चतुर्थ मासे एव निष्क्रमणं संस्कार भवति शिशोः। तथैव प्रश्न 52 मृगया गण्यते। मृगया गण्यते ऑप्शन ए कामजगणे, ऑप्शन बी क्रोधजगणे, सी लोभजगणे, डी मोहजगणे। तर्हि कामजगणे मृगया काम इति उच्यते। अयं प्रश्नः अपि मनुस्मृति ग्रन्थस्य 7म अध्यायतः। तदेव विवादेषु उपदर्शितः व्यवहार वर्तते। एकपात, बी द्विपात, सी त्रिपात, ऑप्शन डी चतुर्पात। वेरी वेरी इंपोर्टेंट 54 प्रश्न। स्मृत्यो विरोधे को बलवान् भवति? स्मृत्योः विरोधे नाम धर्मशास्त्रीय ग्रन्थमध्ये तत्र विरोध परस्पर विरोधे कस्य जयः भवति इति जिज्ञासा। ऑप्शन ए व्यवहार, ऑप्शन बी न्याय, ऑप्शन सी राजा, ऑप्शन डी न्यायाधीश। तर्हि न्यायस्य एव विजयः भवति। याज्ञवल्क्यस्मृति द्वितीय अध्याय। तदेव प्रश्न पीठे प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमै कस्य अयम् उक्तिः? प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रम। ऑप्शन ए कामधेन, ऑप्शन बी नंदिन्या, ऑप्शन सी दिलीपस्य, ऑप्शन डी वसिष्ठस्य। तर्हि वसिष्ठस्य राजा दिलीपं प्रति। तदेव शिशुपालतः प्रश्नः अस्ति नमोचि दिशः इत्यत्र पदस्य कः अर्थः? ऑप्शन ए नारदेन, ऑप्शन बी इन्द्रेण, ऑप्शन सी रावेण, ऑप्शन डी माघेन। तर्हि नमोचि दिशा इन्द्रेण सह सम्बन्धः अस्ति। The 57 प्रश्न अस्ति। सर्वथा न कञ्चन स्पृशन्ति शरीरधर्मणाम् उपतापः कस्मात् ग्रन्थात् एतत् वाक्यम् उद्धृतम्? सर्वथा न कञ्चन स्पृशन्ति शरीरधर्मणाम् उपतापः कस्मात् ग्रन्थात् उद्धृतमस्ति? ऑप्शन ए दशकुमारचरितम्, ऑप्शन बी हर्षचरितम्, ऑप्शन सी नैषधीयचरितम्, कादम्बरीतः एव। प्रश्न श्रीकृष्णस्य सम्मुखं गौरवन् नारदः कस्य अभिरामात् रामताम् आचरेत्? आचरेत्। श्रीकृष्णस्य सम्मुखं गौरवर्णः नारदः कस्य अभिरामताम् आचरेत्? ऑप्शन ए सूर्यस्य, ऑप्शन बी कृष्णस्य, चन्द्रमसः, बलदेवस्य। चन्द्रमसः। शिशुपालवधतः प्रश्नः अस्ति माघ विरचितः। अग्रे गच्छामः। प्रश्नः अस्ति 59 इति हेतुस्तद्भवे इति कस्य मतम्? काव्यांग शिक्षाभ्यास इति हेतुस्तद्भवे। ऑप्शन ए जगन्नाथस्य, ऑप्शन बी हेमचंद्रस्य, ऑप्शन डी भागवतस्य, ऑप्शन डी मम्मटस्य। काव्य प्रकाश ग्रंथस्य प्रथम उल्लास तृतीय कारिकायां।
तत्र 60 प्रश्नः अस्ति उपमान उपमेयोः बिम्ब प्रतिबिम्बतं चेत् कस्तत्र अलङ्कारः बिम्ब प्रतिबिम्ब यदा भवति उपमान उपमेयोः मध्ये कः अलङ्कारः भवति इति जिज्ञासा अस्ति तर्हि समीचीनमेव निदर्शनः दीपकः व्यतिरेकः दृष्टान्तः संशयः अस्ति पश्यन्तु मित्राणि अस्तु ध्वनि प्रभेदेषु उत्कृष्टः कः ध्वनि प्रभेदेषु उत्कृष्टः कः इति अलङ्कार ध्वनि ऑप्शन बी भावध्वनि ऑप्शन सी रसध्वनि डी वस्तुध्वनि तर्हि रसध्वनि उत्कृष्ट एव रसध्वनि तथैव प्रश्नः अग्रे गच्छामः 62 हतो अपि लभ्यते सर्गं जित्वा तु लभते यशः इति कुत्र वर्तते मित्राणि श्रीमद्भगवद्गीतायाः द्वितीयाध्याये अपि एतादृशः श्लोकः अस्ति परन्तु एषः श्लोकः तु श्रीमद्भगवद्गीतायाः नास्ति एव ऑप्शन ए उरुभंगे ऑप्शन बी द्रुतकाव्ये ऑप्शन सी कर्णभारे ऑप्शन डी मध्यम व्यायके कर्णभारे भाषस्य हतपि लभते सर्गं जित्वा तु लभते यश इति कुत्र वर्तते कर्णभारे 63 एव जानन्ति प्रश्न यास्यत्यादि सकुन्तलेति हृदयं संस्पृष्टम् उत्कण्ठया कंठोस्तंभितवासुवृत्ति खलु चिंताजड़ दर्शनम कस्य वचनमिदम् ऑप्शन ए दुष्यन्तस्य ऑप्शन बी कौणस्य ऑप्शन डी सी सारदस्य ऑप्शन डी गौतमस्य तर्हि कोणमुनेः तदेव 64 प्रश्न इम्पोर्टेंट प्रश्न अस्ति 64 वितरति गुरुः प्राज्ञः विद्यां यथेव तथा जडे इति उक्ति कस्मिन् नाटके आयाति ऑप्शन ए महावीरचरिते मालती माधवे मालविकाग्निमित्रे उत्तररामचरिते अस्ति भवभूतेः उत्तररामचरिते वितरति गुरु प्राज्ञे विद्या यथेव तथा जडे अस्माकं द्वितीय अंके प्राप्यते उत्तररामचरितस्य द्वितीय अंकः अस्ति एव तथैव प्रश्नः अस्ति मुखसन्धे अंगानि कति सन्ति मुखसन्धे अंगानि कति सन्ति ऑप्शन ए 12 ऑप्शन बी 13 ऑप्शन सी 14 ऑप्शन डी 11 तर्हि 12 एव मुखसन्धे अंगानि सन्ति अस्तु उपक्षेप परिकरः परिन्यास विलोभन एवं सन्ति एव 12 अंगानि सन्ति तथैव प्रश्न पश्यन्तु मुद्राराक्षस नाटके मुद्रा केन सम्बन्धः भवति मुद्राराक्षस नाटके मुद्रा केन सह सम्बन्धः मौळव्यकेतुना सह चाणक्येन सह चन्द्रगुप्तेन सह राक्षसेन सह सम्बन्धः अस्ति तथैव नाट्यशास्त्र अभिनव भारती इति व्याख्यायाः कर्ता कः वेरी वेरी इम्पोर्टेंट नाट्यशास्त्र अभिनव भारती इति व्याख्या केन कृतम् आनंदवर्धन ऑप्शन बी भरत ऑप्शन सी अभिनव गुप्ता ऑप्शन डी धनंजय तर्हि अभिनव गुप्ताचार्यः अभिनव भारती इति टीका अनेन लिखितम् 68 प्रश्न सात्विक भावानां संख्या भवति सात्विक भावानां संख्या भवति 33 बी 9 सी 8 डी 18 तर्हि समीचीनमेव 8 एव सात्विक भावानां संख्या 10 रूपके अस्ति धनंजय कृते 10 रूपक
इतोपि प्रश्नाः सन्ति, शीघ्रमेव समापयामः, चार्ज् अपि नास्ति। लैक् कुर्वन्तु मित्राणि। अग्रे एतादृशं प्रश्नपत्रम् आनीय आगच्छामि अहं, चिन्ता मास्तु। ठीक है, आगे भी हमारा चर्चा चलेगा। पश्यन्तु, पंडित जगन्नाथानुसारं सामान्य वस्तुधनि गुणीभूत व्यंग्य प्रकारश्च कस्मिन् काव्ये प्रभेद अंतर्भवति। वेरी वेरी इंपॉर्टेंट। पंडित राज जगन्नाथ ग्रंथानुसारं रसागंगाधर सामान्य वस्तुधनि गुणीभूत व्यंग्य प्रकारश्च कस्मिन् काव्ये आगच्छति। उत्तम काव्ये, उत्तमतम काव्ये, मध्यम काव्ये तथैव अधम काव्ये। उत्तम काव्ये एव समीचीनम्। तदेव 70 प्रश्नस्ति, तर्क संग्रहे कति द्रव्याणि सन्ति। तर्क संग्रहे कति द्रव्याणि सन्ति। ऑप्शन ए 4, ऑप्शन बी 7, ऑप्शन सी 9, ऑप्शन डी 7। तर्हि द्रव्याणां संख्या तु 9 एव तर्कसंग्रह दृष्ट्यापि। पृथिवी जल तेज वायु आकाश कालः दिक् आत्मा मनः। अस्तु, तथैव तर्कसंग्रहे अभावस्य कति भेदाः। अभावस्य कति भेदाः इति प्रश्नः अस्ति। तर्हि 2, 4, 6, 8, तर्हि 4 अभावः। अस्तु, प्राग्भाव, प्रध्वंसभाव, आत्यन्तभाव, अन्यान्यभाव, अभावस्य चतुर्विधः। तथैव न्यायस्य अवयवाः कति सन्ति इति जिज्ञासा अस्ति। न्यायस्य अवयवाः ऑप्शन ए 3, ऑप्शन बी 5, ऑप्शन सी 7, ऑप्शन डी 9। तर्हि 5 अवयवाः सन्ति न्याये। प्रतिज्ञा हेतु उदाहरणम् उपनयः एवं निगमनः। तदेव 73 तर्कसंग्रहे गुणाः सन्ति। कति गुणाः सन्ति तर्कसंग्रहे इति जिज्ञासा अस्ति। 12, 15, 18, 24। अस्तु, रूप रस गंध स्पर्श संख्या परिमाण इत्यादि 24 गुणाः सन्ति। कतिविध रसः तर्कसंग्रहानुसारं। रस कतिर्विधः अस्ति इति। द्विविधं, चतुर्विधं, षड्विधं, अष्टादशविधं, अष्टविधं। किमर्थम् अष्टविधम् अस्ति इति। बैटरी शो long। तर्हि षड्विधम् एव रसः तर्कशास्त्रदृष्ट्या। तथैव प्रश्नः अस्ति, कति सन्ति हेत्वाभासः। हेत्वाभासः कति सन्ति इति जिज्ञासा। 3, 5, 9, 12। समीचीनमेव 5 हेत्वाभासः सन्ति। अस्तु, सभ्यविचार विरुद्धः सम्प्रतिपक्षः असीधः बाधितश्च। अस्तु मित्राणि, धन्यवादाः। पुनः मिलामः। जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतमातरं। जय जगन्नाथ, जय माता रानी। शुभरात्रि, शुभं भूयात्, कल्याणमस्तु।